ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ध्यानम् खड्गम् चक्रगदेषु चापपरिधान् शूलम् भुशुण्डीम् शिरः शङ्खम् सन्दधतीम् करैस्त्रिनयनाम् सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकाम् सेवे महाकालिकाम् यामस्तोत्स्वपिते हरौ कमलजो हन्तुम् मधुम् कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनः कथ्यतेष्टमः निशामय तदुत्पत्तिम् विस्तराद्यदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचिषेऽन्तरे पूर्वम् चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुः शत्रवो भूपाः कोलाविध्वंसिनस्तदा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलार्भिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलम् चापहृतम् तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृतः स्वाम्यः स भूपतिः एकाकी हयमारुह्य जगामगहनम् वनम् तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तस्वापदाकीर्णम् मुनिशिष्योपशोभितम् तस्थो कञ्चित्सकालम् च मुनिना तेन सत्कृतः इतश्चेतश्च विचरंस्तस्मिन्मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वैः पालितम् पूर्वम् मया हीनम् पुरम् हि तत् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ती सदा मदः मम वैरिवशम् जातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यम् प्रसादधनभोजनैः अनुवृत्तिम् ध्रुवम् तेत्य कुर्वन्त्यन्यमहीभृताम् असंयज्ञयशीलैस्तैः कुर्वद्भिः सततम् व्ययम् सञ्चितः सोऽति दुःखेन क्षयम् कोशो गमिष्यति एतच्चान्यच्च सततम् चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकम् ददर्शसः स पृष्टस्तेन कस्त्वम् भो हेतुश्चागमनेऽत्र कः सशोक इव कस्मात्त्वम् दुर्मणा इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच सतम् वैश्यः प्रश्रयावनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाम् कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहम् न वेत्मि पुत्राणाम् कुशलाकुशलादिगाम् प्रवृत्तिम् स्वजनानाम् च दाराणाम् चात्र संस्थितः किम् नु तेषाम् गृहे क्षेममक्षेमम् किन्नु साम्प्रतम् कथम् ते किन्नु सद्वृत्ता दुर्वृत्ताः किम् नु मे सुताः राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किम् भवतः स्नेहमनुबध्नाति मानसम् वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतम् वचः किम् करोमि न बध्नाति मम निष्ठुरताम् मनः
यैः संत्यज्य पितृस्नेहम् धनलुब्धैर्निराकृतः पतिस्वजनहार्दम् च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणम् चित्तम् द्विगुणेष्वविबन्धुषो तेषाम् कृते मे निःश्वासो दौर्मनस्यम् च जायते करोमि किम् यन्न मनस्तेष्वप्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतम् मुनिम् समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तुतौ यथा न्यायम् यथार्हम् तेन संविदम् उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्यपार्थिवौ राजोवाच भगवन् स्वामहम् प्रष्टुमिच्छाम्येकम् वदस्व तत् दुःखाय यन्मे मनसः स्वचित्तायत्तताम् विना मम त्वम् गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयम् च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः स्वजनेन च संयजकस्तेषु हार्दि तथाप्यति एवमेष तथाहम् च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागजन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागयाति चैवम् पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यम् किन्तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानम् च तन्मनुष्याणाम् यत्तेषाम् मृगपक्षिणाम् मनुष्याणाम् च यत्तेषाम् तुल्यमन्यत्तथोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गाच्छावचञ्जुषु कणमोक्षादृतान् पीड्यमानानपि क्षुधान् मानुषामनुजव्याघ्रसाभिलाषास्तुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किम् न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः महामाया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेष्टैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वम् जगते तच्चराचरम् सैषा प्रसन्ना वरदा नृणाम् भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि सा देवी महामायेति याम् भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किम् द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वम् श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदम् ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयताम् मम देवानाम् कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्राम् यदा विष्णुर्जगत्येकार्णवीकृते आस्तीर्यशेषमभजत्कल्पाम् ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुम् ब्रह्माणमुद्यतौ सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तम् च जनार्दनम् तुष्टावयोगनिद्राम् तामेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयाम्
विश्वेश्वरीम् जगद्धात्रीम् स्थितिसंहारकारिणीम् निद्राम् भगवतीम् विष्णोरतुलाम् तेजसः प्रभुः ब्रह्मोवाच त्वम् स्वाहा त्वम् स्वधा त्वम् हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वम् देवि जननी परा त्वयैतद्धार्यते विश्वम् त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमत्स्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वम् स्थितिरूपा च पालने तथा संहृतिरूपाम् ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी प्रकृतिस्त्वम् च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वम् श्रीस्त्वमीश्वरी त्वम् ह्रीस्त्वम् बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वम् शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणाम् परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिस्ता त्वम् किम् स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्पात्यत्तियो जगत् सोऽपि निद्रावशम् नीतः कस्त्वाम् स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वाम् कस्तोतुम् शक्तिमान् भवेत् सा त्वमित्थम् प्रभावैस्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैकभौ प्रबोधम् च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवम् स्तुता तदा देवी तामसी तत्र वेधसा विष्णो प्रबोधनार्थाय निहन्तुम् मधुकैकभौ नेत्रास्य नासिका बाहुहृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात्ततस्तदृशे च तौ मधुकैटभौ दुरात्मानापतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तुम् ब्रह्माणम् जनितोद्यमौ समुत्थाय ततस्ताभ्याम् वियुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोऽस्मत्तो प्रियतामिति केशवम् श्रीभगवानुवाच भवेदामद्य मे तुष्टो मम वध्यानुभावपि किमन्येन वरेणात्र एतावद्धिवृतम् मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयम् जगत् विलोक्यताभ्याम् गतितो भगवान् कमलेक्षणः आवाम् जहि न यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैचिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयम् प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः। ॐ मध्यमचरित्रस्य विष्णुर्ऋषिर्महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गा बीजम् वायुस्तत्त्वम् यजुर्वेदस्वरूपम्
श्रीमहालक्ष्मी प्रीत्यर्थम् मध्यमचरित्रजपे विनियोगः। ध्यानम्। ॐ अक्षस्रक्परशुम् गदेषु कुलिशम् पद्मम् धनुष्कुण्डिकाम् दण्डम् शक्तिमसिम् च चर्मजलजम् घण्टाम् सुराभाजनम् शूलम् पाशसुदर्शने च दधतीम् हस्तैः प्रसन्नाननाम् सेवे सैरिभमर्दिनीमिह महालक्ष्मीम् सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धम् पूर्णमब्धशतम् पुरा महिषे सुराणामधिपे देवानाम् च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यम् पराजितम् जित्वा सकलान् देवानिन्द्रो भोन्महिषासुरः ततः पराजिता देवाः पद्मयोनिम् प्रजापतिम् पुरस्कृत्य गतास्तत्र यत्प्रेष गरुडध्वजौ यथा वृत्तम् तयोस्तद्वन्महिषासुरचेष्टितम् त्रिदशाः कथयामासुर्देवाभिभवविस्तरम् सूर्येन्द्राग्निलेन्दूनाम् यमस्य वरुणस्य च अन्येषाम् चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेन दुरात्मना एतद्वः कथितम् सर्वममरारि विचेष्टितम् शरणम् वः प्रपन्ना स्मो वधस्तस्य विचिन्त्यताम् इत्थम् निशम्य देवानाम् वचांसि मधुसूदनः चकारकोपम् शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्पतः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषाम् चैव देवानाम् शक्रादीनाम् शरीरतः निर्गतम् सुमहत्तेजस्तच्चैक्यम् समगच्छत अतीव तेजसः कूटम् ज्वलन्तमिव पर्वतम् दर्शुस्ते सुरास्तत्र ज्वालाव्याप्तनिरन्तरम् अतुलम् तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थम् तदभून्नारी व्याप्तलोकत्रयम् त्विषा यदभूच्छाम्भवम् तेजस्तेनाजायत तन्मुखम् याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मम् मध्यम् चैन्द्रेण चाभवत् वारुणेन च जङ्घोरूनिदम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनाम् च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्वितयम् जज्ञे तथा पावकतेजसा भ्रुवौ च संजयोस्तेजः श्रवणावनिलस्य च अन्येषाम् चैव देवानाम् सम्भवस्तेजसाम् शिवा ततः समस्तदेवानाम् तेजोराशिसमुद्भवाम् ताम् विलोक्यमुदम् प्रापुरमरा महिषार्दिताः शूलम् शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रम् च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खम् च वरुणः शक्तिम् ददौ तस्यै हुताशनः मारुतो दत्तवान् शापम् बाणपूर्णे तथेषुधी वज्रमिन्द्रः समुत्पाद्य पुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैलावताद्गजात् कालदण्डाद्यमो दण्डम् पाशम् चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालाम् ददौ ब्रह्माकमण्डलुम् समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गम् तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलम् हारमजरे च तथाम्बरे चूडामणिम् तथा दिव्यम् कुण्डले कटकानि च अर्धचन्द्रम् तथा शुभ्रम् केयूरान् सर्वबाहुषु नूपरो विमलौ तद्वत्त्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुम् चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यम् च दर्शनम्
अम्लानपङ्कजाम् मालाम् शिरस्युरसि चापराम् अददज्जलधिस्तस्यै पङ्कजम् चातिशोभनम् हिमवान् वाहनम् सिंहम् रत्नानि विविधानि च तदावशून्यम् सुरया पानपात्रम् धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारम् ददौ तस्यै धत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टः सम्मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितम् नभः अमायतातिमहता प्रतिशब्दो महानभूत् चक्षुभः सकलालोकाः समुद्राश्च कम्बिरे तचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदातामूषः सिंहवाहिनीम् तुष्टुवर्मुनयश्चैनाम् भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तम् संक्षुब्धम् त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्फुरुदायुधाः आः किमेतदिति क्रोधादाभाष्यमहिषासुरः अभ्यधावतम् शब्दमशेषैरसुरैर्वृतः स ददर्श ततो देवीम् व्याप्तलोकत्रयाम् त्विषा पादाक्रान्त्या नतभुवम् किरीटोल्लिखिताम्बराम् क्षोभिताशेषपातालाम् धनुर्ज्यानि स्वनेन ताम् दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थिताम् ततः प्रववृते युद्धम् तया देव्यासुरद्विषाम् शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरम् महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिरुदग्राख्यो महासुरः अयुध्यदायुतानाम् च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैरसिलो महासुरः अयुतानाम् शतैः षड्भिर्बाष्कलो युधे रणे गजवाजिसहस्रौघैरनेकैः परिवारितः वृतो रथानाम् कोट्या च युद्धे तस्मिन्न युध्यत बिडालाख्यो युतानाम् च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानाम् परिवारितः अन्ये च तत्रायुतशो रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानाम् दन्तिनाम् तथा हयानाम् च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिबालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपुः शक्तिः केचित्पाशांस्तथा परे देवीम् खड्गप्रहारैस्तु ते ताम् हन्तुम् प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेदनिजशस्त्रास्त्रवर्षिणी अनायस्थानना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो धृतसटो देव्यावाहनकेशरी प्रचारासुरसैन्येषु वनेष्विवहुताशनः निःश्वासान्मुमुचेयांशयुध्यमानारणेऽम्बिका स एव सद्यः सम्भूता गणाः शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहिताः अवादयन्त पटहान् गणाः शङ्खांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वरविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णे खड्गपातैस्तथा परे द्विपोथितानि पातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरम् मुसलेन भृशम् हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि
निरन्तराश्चरौघेन कृताः केचिद्रणाजिरे श्येनानुकारिणः प्राणान् मुमुजुस्त्रिदशार्दनाः केषाञ्चिद्बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्याम् महासुराः एकपाक्वक्षिचरणाः केचिद्देव्याद्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धायुधुर्देव्या गृहीतपरमायुधाः नृतुश्चापरे तत्र युद्धे तुर्यनयाश्रिताः कबन्धाश्चिन्नशिरसः खड्गशक्तिष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभोत्समहारणः शोणितौघा महानद्यः सद्यस्तत्र प्रसुश्रुवः मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम् क्षणेन तन्महासैन्यमसुराणाम् तथाम्बिका निन्ये क्षयम् यथा वृन्निः तृणदारुमहाचयम् स च सिंहो महानादमुत्सृजन् धृतकेशरः शरीरेभ्यो मरारीणामसूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतम् युद्धम् महासुरैः यथैषाम् तुतुषुर्देवाः पुष्पवृष्टिमुचो दिवि ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः ध्यानम् ॐ उद्यद्भानुसहस्रकान्तिवरुणक्षौमाम् शिरोमालिकाम् रक्तालिप्तपयोधराम् जपवटीम् विद्यामभीतिम् वरम् हस्ताब्जैर्दधतीम् त्रिनेत्रविलसद्भक्तारविन्दश्रियम् देवीम् बद्धहिमाम् सुरत्नमुकुटाम् वन्दे रविन्दस्थिताम् ॐ ऋषिरुवाच निहन्यमानम् तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययो योद्धुमथाम्बिकाम् स देवीम् शरवर्षेण ववर्षसमरे सुरः यथा मेरुगिरे शृङ्गम् तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारम् चैव वाजिनाम् चिच्छेद च धनुः सद्यो ध्वजम् चातिसमुच्छ्रितम् विव्याध चैव गात्रेषु छिन्नधन्वानमाशुकैः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत ताम् देवीम् खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजम् प्राप्य पफालनृपनन्दन ततो जग्राहशूलम् स कोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्याम् महासुरः जाज्वल्यमानम् तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतन् शूलम् देवी शूलममुञ्चत तच्छूलम् शतधातेन नीतम् स च महासुरः हते तस्मिन्महावीर्ये महिषस्य चमूपतौ आजगामगजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिम् मुमोचाथ देव्यास्तामम्बिकाद्रुतम् हुङ्काराभिहताम् भूमौ पातयामास निष्प्रभाम् भग्नाम् शक्तिम् निपतिताम् दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलम् बाणैस्तदपि साच्छिनत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानो ततस्तौ तु तस्मान्नागान्महीम् गतौ युयुधातेति संरब्धो प्रहारैरतिदारुणैः ततो वेगात्थमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः
देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धतम् बाष्कलम् भिन्दिबालेन बाणैस्ताम्रम् तथान्धकम् उग्रास्यमुग्रवीर्यम् च तथैव च महाहनुम् त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी विडालस्यासिनाकायात् पातयामास वैशिरः दुर्धरम् दुर्मुखम् चोभौ शरैर्निन्येयमक्षयम् एवम् सङ्क्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण कुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्याम् च विदारितान् वेगेन कांश्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकमभ्यधावतसोऽसुरः सिंहम् हन्तुम् महादेव्या कोपम् चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः कुडक्षुण्णमहीतलः शृङ्गाभ्याम् पर्वतानुश्चांश्चिक्षेप च ननाद च वेगभ्रमणविक्षुण्णा महीतस्य व्यशीर्यत लाङ्गूलेनाहतश्चाभ्यः प्लावयामास सर्वतः भूतशृङ्गविभिन्नाश्च खण्डम् खण्डम् ययुर्धनाः श्वासानिलास्ताः शतशो निपेतुर्नभसोचलाः इति क्रोधसमाध्मातमापतन्तम् महासुरम् दृष्ट्वा सा चण्डिका कोपम् तत्त्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वैपाशम् तम् बबन्ध महासुरम् तत्याजमाहिषम् रूपम् सोऽपि बद्धो महामृधे ततः सिंहो भवत्सज्ञो यावत्तस्याम्बिकाशिरः छिनत्ति तावत्पुरुषः खड्गपाणिरदृश्यत तत एवाशु पुरुषम् देवी चिच्छेदसायकैः तम् खड्गचर्मणा सार्धम् ततः सोऽभोन्महागजः करेण च महासिंहम् तम् चकर्ष जगर्ज च कर्षतस्तु करम् देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषम् वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यम् सचराचरम् ततः क्रुद्धा जगन्माता चण्डिका बाणमुत्तमम् पपौ पुनः पुनश्चैव जहासारुणलोचना ननर्द चासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्याम् च चिक्षेप चण्डिकाम् प्रतिभूधरान् सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तम् मदोद्धूतमुखरागाकुलाक्षरम् देव्युवाच गर्ज गर्ज क्षणम् मूढमधु यावत्पिबाम्यहम् मया त्वयहते त्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढातम् महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात्ततः अर्धनिष्क्रान्त एवासीद्देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः ततो हाहाकृतम् सर्वम् दैत्यसैन्यम् ननाशतत् प्रहर्षम् च परम् जग्मुः सकला देवतागणाः तुष्टुपुस्ताम् सुरा देवीम् सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नृतश्चाप्सरो गणाः ओम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः। ध्यानम् ॐ कालाभ्याभाम् कटाक्षैररिकुलभयदाम् मौलिबद्धेन्दुरेखाम् शङ्खम् चक्रम् कृपाणम् त्रिशिखमपि करैरुद्वहन्तीम् त्रिनेत्राम् सिंहस्कन्धाधिरूढाम् त्रिभुवनमखिलम् तेजसा पूरयन्तीम् ध्यायेद्दुर्गाम् जयाख्याम् त्रिदश परिवृताम् सेविताम् सिद्धिकामैः। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये
तस्मिन् दुरात्मनि सुरारिबले च देव्या ताम् तुष्टुवः प्रणति नम्रशिरोधराम् सा वाग्भिः प्रहर्ष पुलकोद्गमचारुदेहाः देव्या यया ततमिदम् जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्याम् भक्त्या नतास्मभिदधातु शुभानि सा नः यस्याः प्रभावमतुलम् भगवाननन्तः ब्रह्माहरश्च न हि वक्तुमलम् बलम् च सा चण्डिकाखिलजगत्परिपालनाय नाशाय ताशुभभयस्य मतिम् करोतु या श्रीस्वयम् सुकृतिनाम् भवनेष्वलक्ष्मीः पापात्मनाम् कृतधियाम् हृदयेषु बुद्धिः श्रद्धा सताम् कुलजनप्रभवस्य लज्जा ताम् त्वाम् नतास्म परिपालय देवि विश्वम् किम् वर्णयाम तव रूपमचिन्त्यमेतत् किम् चातिवीर्यमसुरक्षयकारि भूरि किम् चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगताम् त्रिगुणापि दोषैः न ज्ञायते हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदम् जगदंशभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिम् प्रयाति सकलेषु मखेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतुः उच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यते सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैः विद्यादिसा भगवती परमा हि देवी शब्दात्मिका सुविमलर्घ्यजुषाम् निधानम् उद्गीतरम्यपदपाठवताम् च साम्नाम् देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगताम् परमार्तिहन्त्री मेधासि देवि विदिताखिलशास्त्रसारा दुर्गादिदुर्गभवसागरनौरसङ्गा श्रीः कैतभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलम् परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतम् प्रहृतमात्तरुषा तथापि वक्त्रम् विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितम् भ्रुकुटीकरालम् उद्यच्छशाङ्कसदृशच्छवियन्न सद्यः प्राणान्मुमोच महिषस्तदतीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन देवि प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतत् नीतम् बलम् सुविपुलम् महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषाम् यशाम् स न च सीदति धर्मवर्गः धन्यास्त एव निभृतात्मजभृत्यधारा येषाम् सदाभ्युदयदा भवती प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्माणि अत्यादृतः प्रतिदिनम् सुकृतीकरोति स्वर्गम् प्रयाति च ततो भवती प्रसादात् लोकत्रये विफलदा ननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभाम् ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता एभिर्हतैर्जगदुपैति सुखम् तथैते कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगम्य दिवम् प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किम् न भवती प्रकरोति भस्म सर्वासुरानरिषु यत्प्रहिनोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थम् मतिर्भवति तेष्वपितेति साध्वी खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन ऋषोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुखण्डयोऽज्ञाननम् तव विलोकयताम् तदेतत् दुर्वृत्तवृत्तशमनम् तव देवि शीलम्
रूपम् तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यम् च हन्तृहृतदेव पराक्रमाणाम् वैरिष्वपि प्रकटितैव दया त्वयेत्थम् केनोपमा भवतु तेऽस्य पराक्रमस्य रूपम् च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलम् रिपुनाशनेन त्रातम् त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवम् रिपुगणाभयमप्यपास्तम् अस्माकमुन्मदसुरारिभवम् नमस्ते शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके दण्डास्वनेन नः पाहि चापज्यानि स्वनेन च प्राच्याम् रक्ष प्रतीच्याम् च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्याम् तथेश्वरि सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मांस्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवम् स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगताम् धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच प्रियताम् त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितम् देवा ऊचुः भगवत्या कृतम् सर्वम् न किञ्चिदवशिष्यते यदयम् निहतः शत्रुरस्माकम् महिषासुरः यदि चापि परो देयस्त्वयास्माकम् महेश्वरी संस्मृता संस्मृता त्वम् नो हिंसेथाः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वाम् स्तोष्यत्यमलानने तस्य वित्कर्ति विभवैर्धनदारादिसम्पदाम् वृद्धये अस्मत्प्रसन्ना त्वम् भवेथाः सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इत्येतत्कथितम् भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानाम् तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानाम् देवानामुपकारिणी तच्छृणुष्व मया ख्यातम् यथावत् कथयामि ते ह्रीम् ओम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। ओम् अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप्छन्दः भीमाशक्तिः भ्रामरी बीजम् सूर्यस्तत्त्वम् सामवेदस्वरूपम् महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम् ओम् घण्टाशूलहलानि शङ्खमुसले चक्रम् धनुस्सायकम् हस्ताब्जैर्दधतीम् घनान्तविलसच्छीताम् सुतुल्यप्रभाम् गौरीदेहसमुद्भवाम् त्रिजगतामाधारभूताम् महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ओम् क्लीम् ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्याम् सजीवतेः त्रैलोक्यम् यज्ञभागाश्च हृदा मदबलाश्रयात् तावेव सूर्यताम् तद्वदधिकारम् तथैन्दवम् कौबेरमथयाम्यम् च चक्राते वरुणस्य च तावेव पवनध्विम् च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः कृताधिकारास्त्रिदशास्ताभ्याम् सर्वे निराकृताः
महासुराभ्याम् ताम् देवीम् संस्मरन्त्यपराजिताम् तयास्माकम् वरो दत्तो यथापत्सु स्मृताखिलाः भवताम् नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिम् देवा हिमवन्तम् नगेश्वरम् जग्मुस्तत्र ततो देवीम् विष्णुमायाम् प्रतुष्टुवुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततम् नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मताम् रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततम् नमः कल्याण्यै प्रयताम् वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैवृत्यै भूभृताम् लक्ष्म्यै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपालायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततम् नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानाम् चाखिलेषु या भूतेषु सततम् तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः सुरासुरैः पूर्वमभीष्टसंशयात्
तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः या साम्प्रतम् चोद्धरदैत्यताभितैः अस्माभिरीशा च सुरैर्नमस्यते या तस्मृता तत्क्षणमेवहम् दिनः सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवम् स्तवादियुक्तानाम् देवानाम् तत्र पार्वती स्नातुमभ्याययौ तो ये जाह्नव्या नृपनन्दन सा ब्रवीत्तान् सुरान् शुभ्रोर्भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्याः समुद्भूता ब्रवीच्छिवा स्तोत्रम् ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्याम् विनिर्गतायाम् तु कृष्णाभूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकाम् परम् रूपम् बिभ्राणाम् सुमनोहरम् ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ताभ्याम् शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम् नैव तादृक्वचिद्रूपम् दृष्टम् केनचिदुत्तमम् न्यायताम् काप्यसौ देवी गृह्यताम् चासुरेश्वर स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्विषा सा तु तिष्ठति दैत्येन्द्र ताम् भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतम् भान्ति ते गृहे ऐरावतः समानीतो गजरत्नम् पुरन्दरात् पारिजाततरुश्चायम् तथैवोच्चैश्रवाहयः विमानम् हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतम् यदासीद्वेधसोऽद्भुतम् निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीम् ददौ चाभ्यर्मालामम्लानपङ्कजाम् छत्रम् ते वारुणम् गेहे काञ्चनस्रावितिष्ठति तथायम् स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरीशत्वया हृता पाशस्थलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याभिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि एवम् दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिरुवाच निशम्येति वचः शुम्भः सतदा चण्डमुण्डयोः प्रेषयामास सुग्रीवम् दूतम् देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान्मम यथा चाभ्येति सम्प्रीत्या तथा कार्यम् त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी ताम् ततः प्राह श्लक्ष्णम् मधुरया गिरा दूत उवाच देवि दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहम् प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहतार्घ्यः सर्वासु यस्तदा देवयोनिषु निर्जिता किल दैत्यारिः स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलम् मम देवावशानुगाः यज्ञभागानहम् सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नम् च हृत्वा देवेन्द्रवाहनम् क्षीरोदमथनोद्भूतमश्वरत्नम् ममामरैः उच्चैः श्रवसतम् ज्ञान्ततत्प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषूरकेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूताम् त्वाम् देवि लोके मन्यामहे वयम् सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् माम् वा ममानुजम् वापि निशुम्भमुरुविक्रमम् भज त्वम् चञ्चलापाङ्गिरत्नभूतासि वै यतः
परमैश्वर्यमतुलम् प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहताम् व्रज। ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्राययेदम् धार्यते जगत्। देव्युवाच सत्यमुक्तम् त्वया नात्र मिथ्या किञ्चित् त्वयोदितम् त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापितादृशः किम् तत्र यत्प्रतिज्ञातम् मिथ्या तत्क्रियते कथम् श्रूयतामल्पबुद्धित्वात् प्रतिज्ञा या कृता पुरा यो माम् जयति सङ्ग्रामे यो मे दर्पम् व्यपोहति यो मे प्रतिफलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः माम् जित्वा किम् चिरेणात्र पाणिम् गृह्णातु मे लघु। दूत उवाच अवलिप्तासि मैवम् त्वम् देवि ब्रूहि ममाग्रतः त्रैलोक्येकः पुमांस्तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानाम् सर्वे देवानवैयुधि तिष्ठन्ति सम्मुखे देवि किम् पुनः स्त्रीत्वमेकिका इन्द्राद्याः सकला देवास्तस्थुर्येषाम् न संयुगे शुम्भादीनाम् कथम् तेषाम् स्त्रीप्रयास्यसि सम्मुखम् सा त्वम् गच्छ मयैवोक्ता पार्श्वम् शुम्भनिशुम्भयोः केशाकर्षणनिर्धूतगौरवामागमिष्यसि। देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान् किम् करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्त्वम् गच्छ मयोक्तम् ते यदेतत्सर्वमादृतः तदा चक्ष्वासुरेन्द्राय स च युक्तम् करोतु तत्। ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये देव्या दूतसंवादो नाम पञ्चमोऽध्यायः। ध्यानम् ॐ नागाधीश्वरविष्टराम् फणिफणोत्तम् सोरुरत्नावली भास्वद्देहलताम् दिवाकरनिभाम् नेत्रत्रयोद्भासिताम् मालाकुम्भकपालनीरजकराम् चन्द्रार्धचूडाम् पराम् सर्वज्ञेश्वरभैरवाङ्कनिलयाम् पद्मावतीम् चिन्तये। ॐ ऋषिरुवाच इत्याकर्ण्यवचो देव्याः सदूतोमर्षपूरितः समाजष्टसमागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट्टतः सक्रोधः प्राह दैत्यानामधिपम् धूम्रलोचनम् हे धूम्रलोचनाशु त्वम् स्वसैन्यपरिवारितः कामानयबलाद्दुष्टाम् केशाकर्षणविह्वलाम् तत्परित्राणदः कश्चिद्यदिवोत्तिष्ठते परः स हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रम् स दैत्यो धूम्रलोचनः वृतषष्ट्या सहस्राणामसुराणाम् द्रुतम् ययौ स दृष्ट्वा ताम् ततो देवीम् तुहिनाचलसंस्थिताम् जगादोच्चैः प्रयाहीति मूलम् शुम्भनिशुम्भयोः न चेत्प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलानयाम्येष केशाकर्षणविह्वलाम्। देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेव ततः किम् ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तम् भस्मसा चकाराम्बिका ततः अथ क्रुद्धम् महासैन्यमसुराणाम् तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वथैः ततोऽधुतसतः कोपात् कृत्वा नादम् सुभैरवम् पपातासुरसेनायाम् सिंहो देव्यास्ववाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् स जगान महासुरान्
केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरम् कोष्ठादन्येषाम् धुतकेसरः क्षणेन तद्बलम् सर्वम् क्षयम् नीतम् महात्मना तेन केसरिना देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरम् देव्या निहतम् धूम्रलोचनम् बलम् चक्षयितम् कृत्स्नम् देवी केसरिना ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुलिताधरः आज्ञापयामास जतौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयताम् लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्याम् हतायाम् दुष्टायाम् सिंहे च विनिपातिते शीघ्रमागम्यताम् बद्ध्वा गृहीत्वा तामथाम्बिकाम् ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शुम्भनिशुम्भसेनानी धूम्रलोचनवधो नाम षष्ठोऽध्यायः ध्यानम् ॐ ध्यायेयम् रत्नपीठे शुककलपठितम् शृण्वतीम् श्यामलाङ्गीम् न्यस्तैकाङ्घ्रिम् सरोजे शशिशकलधराम् पल्लकीम् वादयन्तीम् कल्हाराबद्धमालाम् नियमितविलसच्चोलिकाम् रक्तवस्त्राम् मातङ्गीम् शङ्खपात्राम् मधुरमधुमदाम् चित्रकोद्भासिभालाम् ॐ ऋषिर्वाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता युजुरभ्युद्यतायुधाः ददृशुस्ते ततो देवीमीषद्धासाम् व्यवस्थिताम् सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा ताम् समादातुमुद्यमम् चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्ये तत्समीपगाः ततः कोपम् चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्या वदनम् मशीवर्णमभूत्तदा भ्रुकुटीकुटिलात् तस्या ललाटफलकादृतम् कालीकरालवदना विनिष्क्रान्तातिपाशिनी विचित्रखड्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्मपरिधाना शुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् पार्ष्णिग्राहाङ्कुशग्राहि योधघण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधम् तुरगैरथम् सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यतिभैरवम् एकम् जग्राहकेशेषु ग्रीवायामथ चापरम् पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनाम् तद्बलम् सर्वमसुराणाम् दुरात्मनाम् ममर्दा भक्षयच्चान्यानन्यांश्चाताडयत्तथा असिना निहताः केचित् केचित् खड्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलम् सर्वमसुराणाम् निपातितम् दृष्ट्वा चण्डोभिरुद्रावताम् कालीमतिभीषणाम् सरवर्षैर्महाभीमैर्भीमाक्षीम् ताम् महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विशमानानि तन्मुखम्
बभुर्यथार्कबिम्बानि सुबहूनि घनोदरम् ततो जहासातिरुषा भीमम् भैरवनादिनी कालीकरालवक्त्रान्तर्दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहम् देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डोऽभ्यधावत्ताम् दृष्ट्वा चण्डम् निपातितम् तमप्यपातयद्भूमौ सा खड्गाभिहतम् वृषा हतशेषम् ततः सैन्यम् दृष्ट्वा चण्डम् निपातितम् मुण्डम् च सुमहावीर्यम् दिशो भेदे भयातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासमिश्रमभ्येत्य चण्डिकाम् मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयम् शुम्भम् निशुम्भम् च हनिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीम् कल्याणी ललितम् चण्डिका वचः यस्माच्चण्डम् च मुण्डम् च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवि भविष्यसि ओम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये चण्डमुण्डवधो नाम 7मोऽध्यायः। ध्यानम् ॐ अरुणाम् करुणातरङ्गिताक्षीम् धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृताम् मयूखैः अहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोपपराधीनचेताः शुम्भः प्रतापवान् उद्योगम् सर्वसैन्यानाम् दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनाम् चतुरशीतिर्निर्यान्वस्वबलैर्वृताः कोटिवीर्याणि 50 कुलानि वै 100 कुलानि धौम्राणाम् निर्गच्छन्तु ममाज्ञया कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः आयान्तम् चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम् ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत् धनुर्जा सिंहघण्टानाम् नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना तम् निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषाम् भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश गुह विष्णूनाम् तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकाम् ययुः यस्य देवस्य यद्रूपम् यथाभूषणवाहनम् तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशार्ङ्गखड्गहस्ताभ्युपाययौ
यज्ञवाराहमतुलम् रूपम् या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीम् बिभ्रती तनुम् नारसिंही नृसिंहस्य बिभ्रती सदृशम् वपुः प्राप्ता तत्र सताक्षेपक्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवैन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथाशक्रस्तथैव सा ततः परिवृतस्ताभिदीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रम् मम प्रीत्याह चण्डिकाम् ततो देवि शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चाधूम्रजटिलमीशानमपराजिता दूतत्वम् गच्छ भगवन् पार्श्वम् शुम्भनिशुम्भयोः ब्रूहि शुम्भम् निशुम्भम् च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभताम् देवाः सन्तु हविर्भुजः यूयम् प्रयात पातालम् यदि जीवितुमिच्छथ बलावलेपाधत चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्छिवाः पिशितेन वः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयम् शिवदूतीति लोकेऽस्मिंस्ततः सा ख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः सर्वाख्यातम् महासुराः अमर्षापूरिता जग्गुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्तृष्टिवृष्टिभिः ववर्षुरुद्धतामर्षास्ताम् देवीममरारयः सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिच्छेदलीलयात्मातधनुर्मुक्तैर्महेषुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खड्वाङ्गपोथिताम् शारीन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेपहतवीर्यान् हतौजसः ब्रह्माणी चाकरोन् शत्रून् येन येन स्मधावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जघानकौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः हेतुर्विदारिताः पृथ्व्याम् रुधिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षसः वाराहमूर्त्यान्यवतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ती महासुरान् नारसिंही च चारादौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुराः शिवदूत्यभिदूषिताः पेतुः पृथिव्याम् पतितांस्तांश्चखादाथसा तदा इति मातृगणम् क्रुद्धम् मर्दयन्तम् महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्याम् तत्प्रमाणस्तदासुरः युयुधे स गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् कुलिशेनाहतस्याशु बहुसुस्रावशोणितम् समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि युयुधस्तत्र पुरुषा रक्तसम्भवाः समम् मातृभिरत्युग्रशस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाहरक्तम् पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनम् चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तम् तत्प्रमाणैर्महासुरैः शक्त्या जघानकौमारी वाराही च तथासिना
माहेश्वरी त्रिशूलेन रक्तबीजम् महासुरम् स चापि गदया दैत्यः सर्वा एवाहनत्पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्याह तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तोघस्तेनासङ्क्षतशोऽसुराः तैश्चासुरासृक्सम्भूतैरसुरैः सकलम् जगत् व्याप्तमासीत्ततो देवा भयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीम् चामुण्डे विस्तीर्णम् वदनम् कुरु मच्छस्वपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वम् वक्त्रेणानेन वेगिना भक्षयन्ती चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयम् दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोक्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा ताम् ततो देवी शूलेनाभिजघानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वा जघानाथ गदया तत्र चण्डिकाम् न चास्या वेदनाम् चक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहात्तु बहुशुस्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता ये स्या रक्तपातान् महासुराः तांश्चखादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिरिष्टिभिः जघानरक्तबीजम् तम् चामुण्डापीतशोणितम् सपपातमहीपृष्ठे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप तेषाम् मातृगणो जातो ननर्ता शृङ्मदोद्धतः इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये रक्तबीजवधो नाम अष्टमोऽध्यायः। ध्यानम् ॐ बन्धूककाञ्चननिभम् रुचिराक्षमालाम् पाशाङ्कुशौचवरदाम् निजबाहुदण्डैः बिभ्राणबिन्दुशकलाभरणम् त्रिनेत्रम् अर्धाम्बिकेशमनिशम् वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातम् भगवन् भवता मम देव्याश्चरितमाहात्म्यम् रक्तबीजवधाश्रितम् भूयश्चेच्छाम्यहम् श्रोतुम् रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिरुवाच चकारकोपमतुलम् रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानम् महासैन्यम् विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोत मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटाः क्रुद्धा हन्तुम् देवीमुपाययुः आजगामः वीर्यशुम्भो विश्वबलैर्वृतः निहन्तुम् चण्डिकाम् कोपात् कृत्वा युद्धम् तु मातृभिः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रम् मेघयोरिव वर्षतोः चिच्छेदास्ताञ्छरांस्ताभ्याम् चण्डिका स्वशरोत्तरैः ताडयामास चाङ्गेषु शस्त्रोघैरसुरेश्वरौ निशुम्भो निशितम् खड्गम् चर्म चादाय सुप्रभम् अताडयन्मूर्ध्निसिंहम् देव्या वाहनमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशु चिच्छेदचर्म चाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिम् चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गताम् कोपाध्मातो निशुम्भोत शूलम् जग्राहदानवः आयातम् मुष्टिपातेन देवी तच्चाप्यचूर्णयत्
आविद्याथ गदाम् सोऽपि चिक्षेप चण्डिकाम् प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तम् तमायान्तम् दैत्यपुङ्गवम् आहत्य देवी बाणोघैरपातयत भूतले तस्मिन् निपतिते भूमो निशुम्भे भीमविक्रमे भ्रातर्यतीव सङ्क्रुद्धः प्रययो हन्तुमम्बिकाम् सररस्तस्तथात्युच्चैर्गृहीत परमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषम् बभौ नभः तमायान्तम् समालोक्य देवी शङ्खमवादयत् ज्याशब्दम् चापि धनुषश्चकारातीव दुःसहम् पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानाम् तेजोवधविधायिना ततः सिंहो महानादैस्त्यादितेभमहामदैः पूरयामास गगनम् गाम् तथैव दिशो दश ततः कालीम् समुत्पत्य गगनम् क्ष्मामताडयत् कराभ्याम् तन्निदानेन प्राक्खणास्ते तिरोहिताः अट्टाट्टहासमशिवम् शिवदूती चकारः तैः शब्दैरसुरास्त्रेषु शुम्भः कोपम् परम् ययौ दुरात्मम् तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितम् देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्तीवन्निकूटाभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तम् लोकत्रयान्तरम् निर्घातनिस्वरो घोरो जितवानवनीपते शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्प्रहिताञ्छरान् चिच्छेदस्वशरैरुग्रैः शतशोधसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतम् सतताभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघानशरैर्देवीम् कालीम् केसरिणम् तथा पुनश्च कृत्वा बाहूनामयुतम् दनुजेश्वरः चक्रायुधेन दिलिजश्छादयामास चण्डिकाम् ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदतानि चक्राणि स्वशरैः सायकांश्च तान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वै हन्तुम् दैत्यसेना समावृतः तस्यापतत एवाशु गदाम् चिच्छेदचण्डिका खड्गेन शितधारेण शतशूलम् समाददे शूलहस्तम् समायान्तम् निशुम्भममरार्दनम् हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निःसृतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवर्ततः शिरश्चिच्छेदखड्गेन ततोऽसापपतद्भुवि ततः सिंहश्च खादोग्रम् दंष्ट्राक्षुण्णशिरोधरान् असुरांस्तांस्तथा काली शिवदूती तथा परान् कौमारी शक्तिनिर्भिन्नाः केचिन्नेषुर्महासुराः ब्रह्माणी मन्त्रपूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डम् खण्डम् च चक्रेण वैष्णव्यादानवाः कृताः वज्रेण चैन्द्रीहस्ताग्रविमुक्तेन तथा परे केचिद्विनेषुरसुरा केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः ओम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये निशुम्भवधो नाम नवमोऽध्यायः। ध्यानम् ओम् उत्तप्तहेमरुचिराम् रविचन्द्रवह्निनेत्राम् धनुश्चरयुताम् कुशपाशशूलम्
रम्यैर्भुजैश्च दधतीम् शिवशक्तिरूपाम् कामेश्वरीम् हृदि भजामि धृतेन्दुलेखाम्। ॐ ऋषिरुवाच निशुम्भम् निहतम् दृष्ट्वा भ्रातरम् प्राणसंवितम् हन्यमानम् बलम् चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलावलेपाद्दुष्टे त्वम् मा दुर्गे गर्वमावह अन्यासाम् बलमाश्रित्य युध्यसे याति मानिनी। देव्युवाच एकैवाहम् जगत्यत्र द्वितीया काममापरा पश्यैतादुष्टमय्येव विशन्त्यो मद्विभूतयः। ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनो जग्मुरेकैवासीत्तदाम्बिका। देव्युवाच अहम् विभूत्या बहुविरिहरूपैर्यदा स्थिता तत्संहृतम् मयैकैव तिष्ठाम्याजौ स्थिरो भव। ऋषिरुवाच ततः प्रपवृते युद्धम् देव्याः शुम्भस्य चोभयोः पश्यताम् सर्वदेवानामसुराणाम् च दारुणम् शरवर्षैः शितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम्। दिव्यान्यस्त्राणि शतशो मुमुचेयान्यथाम्बिका बभञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः ततः शरशतैर्देवीमाच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम्। ततः खड्गमुपादाय शतचन्द्रम् च भानुमत् अभ्यधावत्तदा देवीम् दैत्यानामधिपेश्वरः तस्यापतत एवाशु खड्गम् चिच्छेदचण्डिका धनुर्मुक्तैः शितैर्बाणैः शर्मचार्ककरामलम् हताश्वस्तदा दैत्यश्चिन्नधन्वा विसारथिः जग्राहमुद्गरम् घोरमम्बिकानिधनोऽद्यतः चिच्छेदापततस्तस्य मुद्गरम् निशितैः शरैः तथापि सोऽभ्यधावत्ताम् मुष्टिमुद्यम्य वेगवान् समुष्टिम् पातयामास हृदये दैत्यपुङ्गवः। देव्यास्तम् चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीम् गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धम् खेतदा दैत्यश्चण्डिका च परस्परम् चक्रतुः प्रथमम् सिद्धमुनिविस्मयकारकम् ततो नियुद्धम् सुचिरम् कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेपधरणीतले सक्षिप्तो धरणीम् प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावतदुष्टात्मा चण्डिकानिधनेच्छया तमायान्तम् ततो देवी सर्वदैत्यजनैश्वरम् जगत्याम् पातयामास भित्त्वा शूलेन वक्षसि सगतासुः पपातोर्व्याम् देवी शूलाग्रविक्षतः चालयन् सकलाम् पृथ्वीम् साभ्युद्वीपाम् सपर्वताम् ततः प्रसन्नमखिलम् हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवापनिर्मलम् चाभवन्नभः उत्पातमेघासोल्काये प्रागासंस्ते शमम् ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्रपातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितम् जगुः अवादयम् तथैवान्येन नृतुश्चाप्सरो गणाः बभुः पुण्यास्तथा वाताः सुप्रभो भूद्दिवाकरः जज्वलुश्चाग्नयः शान्ताः शान्तादिग्जनितस्वनाः। ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये
शुम्भवधो नाम दशमोऽध्यायः। ध्यानम्। ॐ बालरविद्युतिबिन्दुकिरीटाम् तुङ्गकुचाम् नयनत्रययुक्ताम् स्मेरमुखीम् वरदाङ्कुशपाशाभीतिकराम् प्रभजे भुवनेशीम्। ॐ ऋषिरुवाच देव्याहते तत्र महासुरेन्द्रे सेन्द्रासुरावह्नि पुरोगमास्ताम् कात्यायनीम् तुष्टुरिष्टलाभात् विकाशिमत्ताब्ज विकाशिताशाः। देवि प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वम् त्वमीश्वरी देवि चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपाम् स्वरूपस्थितया त्वयैतत् आप्यायते कृत्स्नमलङ्घवीर्ये त्वम् वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजम् परमासि माया सम्मोहितम् देवि समस्तमेतत् त्वम् वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवि भेदाः श्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत् का ते स्तुतिस्तव्यपरापरोक्तिः सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वम् स्तुतास्तुतयेका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवि नारायणि नमोऽस्तु ते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते सृष्टिस्थितिविनाशानाम् शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणि नमोऽस्तु ते शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तु ते हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणि कौशाम्बहक्षरिके देवि नारायणि नमोऽस्तु ते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तु ते मयूरकुक्कुटवृते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणि नमोऽस्तु ते शङ्खचक्रगदाशार्ङ्गगृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोऽस्तु ते गृहीतोऽग्रमहाचक्रे दंष्ट्रोद्धृतवसुन्धरे वराहरूपिणि शिवे नारायणि नमोऽस्तु ते नृसिंहरूपेणोग्रेण हन्तुम् दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तु ते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्रि नारायणि नमोऽस्तु ते शिवदूती स्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तु ते दंष्ट्राकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तु ते लक्ष्मीरज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रि महाविद्ये नारायणि नमोऽस्तु ते मेधे सरस्वतिवरे भूतिभाभ्रवितामसि नियते त्वम् प्रसीदेशे नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तु ते एतत्ते वदनम् सौम्यम् लोचनत्रयभूषितम् पातु नः सर्वभीतिभ्यः कात्यायनि नमोऽस्तु ते ज्वालाकरालमत्युग्रमशेषासुरसूदनम् त्रिशूलम् पातु नो भीतेर्भद्रकालि नमोऽस्तु ते हिनस्ति दैत्यतेजांसि स्वनेनापूर्यया जगत् सा घण्टा पातु नो देवि पापेभ्यो नः सुतानिव असुरासृग्वसा पङ्कचर्चितस्ते करोज्ज्वलः
शुभाय खड्गो भवतु चण्डिके त्वाम् नता वयम् रोगानशेषानपहंसि तुष्टारुष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानाम् न विपन्नराणाम् त्वामाश्रिताख्याश्रयताम् प्रयान्ति एतत्कृतम् यत्कदनम् त्वयाद्यधर्मद्विषाम् देवि महासुराणाम् रूपैरनेकैर्बहुधात्ममूर्तिम् कृत्वाम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु च कात्वदन्या मम त्वगर्तेति महान्धकारे विभ्रामयत्येतदतीव विश्वम् रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयोदस्युबलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वम् परिपासि विश्वम् विश्वेश्वरि त्वम् परिपासि विश्वम् विश्वात्मिका धारयसीति विश्वम् विश्वेशवन्द्या भवती भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः देवि प्रसीद परिपालय नोरिभीतेर्नित्यम् यथासुरवधादधुनैव सद्यः पापानि सर्वजगताम् प्रशमम् नयाशु उत्पादपागजनितांश्च महोपसर्गान् प्रणतानाम् प्रसीद त्वम् देवि विश्वार्तिहारिणि त्रैलोक्यवासिनामीद्ये लोकानाम् वरदा भव देव्युवाच वरदाहम् सुरगणावरम् यन्मनसेच्छथ तम् वृणुध्वम् प्रयच्छामि जगतामुपकारकम् देवा ऊचुः सर्वा बाधा प्रशमनम् त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् देव्युवाच वैवस्वतेऽन्तरे प्राप्ते 28 युगे शुम्भो निशुम्भश्चैवान्यावुत्पत्स्येते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वै प्रचित्तांस्तु दानवान् भक्षयन्त्याश्च तानुग्रान् वै प्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमीकुसुमोपमाः ततो माम् देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततम् रक्तदन्तिकाम् भूयश्च शतवार्षिक्यामनावृष्ट्यामनम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययो निजाम् ततः शतेन नेत्राणाम् निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षीमीति माम् ततः ततोऽहमखिलम् लोकमात्मदेहसमुद्भवैः भरिष्यामि सुराः शाकैरावृष्टेः प्राणधारकैः शाकम्भरीति विख्यातिम् तदा यास्याम्यहम् भुवि तत्रैव च वदिष्यामि दुर्गमाख्यम् महासुरम् दुर्गा देवीति विख्यातम् तन्मे नाम भविष्यति पुनश्चाहम् यदा भीमम् रूपम् कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनाम् त्राणकारणात् तदा माम् मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः भीमादेवीति विख्यातम् तन्मे नाम भविष्यति यदा रुणाख्यस्त्रैलोक्ये महाबाधाम् करिष्यति तदाहम् भ्रामरम् रूपम् कृत्वा सङ्ख्येय षट्पदम् त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरम् भ्रामरीति च माम् लोकास्तदा स्तोष्यन्ति सर्वतः इत्थम् यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहम् करिष्याम्यति संक्षयम् ओम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये देव्या स्तुतिर्नाम 11 ध्यानम् ओम् विद्युद्दामसमप्रभाम् मृगपतिस्कन्धस्थिताम् भीषणाम् कन्याभिः करवालखेटविलसद्धस्ताभिरासेविताम्
हस्तैश्चक्रगदाशिखेटविशिखांश्चापम् गुणम् तर्जनीम् बिभ्राणामनलात्मिकाम् शशिधराम् दुर्गाम् त्रिनेत्राम् भजे। ॐ देव्युवाच एभिस्तवैश्च माम् नित्यम् स्तोष्यते यः समाहितः तस्याहम् सकलाम् बाधाम् नाशयिष्याम्यसंशयम् मधुकैटभनाशम् च महिषासुरघातनम् कीर्तयिष्यन्ति ये तद्वद्वदम् शुम्भनिशुम्भयोः अष्टम्याम् च चतुर्दश्याम् नवम्याम् चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम् न तेषाम् दुष्कृतम् किञ्चिद्दुष्कृतोत्थानचापदः भविष्यति न दारिद्र्यम् न चैवेष्टवियोजनम् शत्रुतो न भयम् तस्य दस्युतो वा न राजतः न शस्त्राननतौ यौघात् कदाचित् सम्भविष्यति तस्मान्ममैतन्माहात्म्यम् पठितव्यम् समाहितैः श्रोतव्यम् च सदा भक्त्या परम् स्वस्त्ययनम् हि तत् उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातम् माहात्म्यम् शमयेन्मम यत्रैतत्पठ्यते सम्यम् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यम् तत्र मे स्थितम् बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वम् ममैतच्चरितमुच्चार्यम् श्राव्यमेव च जानता जानता वापि बलिपूजाम् तथा कृताम् प्रतीक्षिष्याम्यहम् प्रीत्या वह्निहोमम् तथा कृतम् शरत्काले महापूजा क्रियते या च वार्षिकी तस्याम् ममैतन्माहात्म्यम् श्रुत्वा भक्तिसमन्वितः सर्वा बाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यम् तथा चोत्पत्तयः शुभाः पराक्रमम् च युद्धेषु जायते निर्भयः पुमान् रिपवः संक्षयम् यान्ति कल्याणम् चोपपद्यते नन्दते च कुलम् पुंसाम् माहात्म्यम् मम शृण्वताम् शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यम् शृणुयान्मम उपसर्गाश्रमम् यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नम् च नृभिर्दृष्टम् सुस्वप्नमुपजायते बालग्रहाभिभूतानाम् बालानाम् शान्तिकारकम् सङ्घातभेदे च नृणाम् मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणाम् बलहानिकरम् परम् रक्षो भूतपिशाचानाम् पठनादेव नाशनम् सर्वम् ममैतन्माहात्म्यम् मम सन्निधिकारकम् पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणाम् भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते तास्मिन् सकृत्सुचरिते श्रुते श्रुतम् हरति पापानि तथारोग्यम् प्रयच्छति रक्षाम् करोति भूतेभ्यो जन्मनाम् कीर्तनम् मम युद्धेषु चरितम् यन्मे दुष्टदैत्यनिबर्हणम् तस्मिन् श्रुते वैरिकृतम् भयम् पुंसाम् न जायते युष्माभिस्तुतयो याश्च ब्रह्मऋषिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभाम् मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वावृतशून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आघूर्णितो वा वातेन स्थितः पोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे भृशदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्थितोऽपि वा
स्मरन् ममैतच्चरितम् नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितम् मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानाम् तत्रैवान्तरधीयत तेऽपि देवा निरातङ्काः स्वाधिकाराण्यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपो युधि जगद्विध्वंसिनि तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययुः एवम् भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम् तयैतन्मोह्यते विश्वम् सैव विश्वम् प्रसूयते सा याचिता च विज्ञानम् तुष्टा रिद्धिम् प्रयच्छति व्याप्तम् तयैतत्सकलम् ब्रह्माण्डम् मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिम् करोति भूतानाम् सैव काले सनातनी भवकाले नृणाम् सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते सुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तम् पुत्रांशमतिम् धर्मे गतिम् शुभाम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये फलस्तुतिर्नाम 12ोऽध्यायः ध्यानम् बालार्कमण्डलाभासाम् चतुर्बाहुम् त्रिलोचनाम् पाशाङ्कुशवराभीतिर्धारयन्तीम् शिवाम् भजे ऋषिरुवाच एतत्ते कथितम् भूपदेवी माहात्म्यमुत्तमम् एवम् प्रभावा सा देवी ययेदम् धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेगिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणम् परमेश्वरीम् आराधिता सैव नृणाम् भोगस्वर्गापवर्गदा मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः सनराधिपः प्रणिपत्य महाभागम् तमृषिम् शंसितव्रतम् निर्विण्णोति ममत्वेन राज्यापहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाया नदीकुलिन संस्थितः स च वैश्यस्तपस्तेपे देवी सूक्तम् परम् जपन् तौ तस्मिन् कुलिने देव्याः कृत्वा मूर्तिम् महामयीम् अर्हणाम् च क्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारौ यदाहारौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिम् चैव निजगात्रासुबुभुषितम् एवम् समाराधयतोऽस्त्रिभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षम् प्राह चण्डिका देव्युवाच यत्प्रार्थते त्वया भूपत्वया च कुलनन्दन मत्तस्तत्प्राप्यताम् सर्वम् परितुष्टा ददामि तत् मार्कण्डेय उवाच ततो बव्रे नृपो राज्यमभिभ्रंश्यन्यजन्मनि अत्रैव च निजम् राज्यम् हतशत्रुबलम् बलात् सोऽपि वैश्यस्ततो ज्ञानम् बव्रे निर्विण्णमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकम् देव्युवाच स्वल्पैरहोभिर्नृपते स्वम् राज्यम् प्राप्स्यते भवान् हत्वा रिपूणस्खलितम् तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्मदेवाद्विवस्वतः
सावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवर्यत्वया यश्च वरोऽस्मत्तोऽभिवाञ्छितः तम् प्रयच्छामि संसिद्धि तव ज्ञानम् भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितम् वरम् बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता। एवम् देव्या वरम् लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः। एवम् देव्या वरम् लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः। क्लीम् ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये सुरथवैश्ययोर्वरप्रदानम् नाम 13 अध्यायः।